ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंडः द्वयशीति तमोध्यायः दुःस्वप्न प्रकथनम तच्छान्ति निरूपणम च नन्द उवाच श्रुतं सर्वं महाभाग दुःस्वप्नं कथय प्रभो उवाच तं वै भगवान् श्रूयतामिति तद्वचः श्रीभगवान् उवाच स्वप्ने हसति यो हर्षात् विवाहं यदि पश्यति नर्तनं गीतमिष्टं च विपत्तिस्तस्य निश्चितम् दन्तायस्य विभेड्यन्ते विचरन्तं च पश्यति धनहानिर्भवेत्तस्य पीडा चापि शरीरजा अम्यङ्गितस्तु तैलेन यो गच्छेद्दक्षिणां दिशम् करोष्ट्रमहिषारूढो मृत्युस्तस्य न संशयः स्वपने कर्णे जपापुष्पम् अशोकं करवीरकम् विपत्तिस्तस्य तैलं च लवणं यदि पश्यति नग्नां कृष्णां छिन्ननासां शूद्रस्य विधवां तथा कपर्दकं तालफलं दृष्ट्वा शोकमवाप्नुयात् स्वप्ने रुष्टं ब्राह्मणं च ब्राह्मणीं कोपसंयुताम् विपत्तिश्च भवेत्तस्य लक्ष्मीर्याति गृहध्रुवम् वनपुष्पं रक्तपुष्पं पलाशं च सुपुष्पितं कार्पासं शुक्लवस्त्रं च दृष्ट्वा दुःखमवाप्नुयात् गायन्तीं च हसन्तीं च कृष्णाम्बरधरां स्त्रियं दृष्ट्वा कृष्णां च विधवां नरो मृत्युमवाप्नुयात् देवता यत्र नृत्यन्ति गायन्ति च हसन्ति च आस्फोटयन्ति धावन्ति तस्य देहो मरिष्यति वान्तं मूत्रं पुरीशं च वैद्यं रौप्यं सुवर्णकं प्रत्यक्षमथवा स्वप्ने जीवितं दशमावधि कृष्णाम्बरधरां नारीं कृष्णमाल्याणुलेपनाम् उपगूहति यस्वप्ने तस्य मृत्युर्भविष्यति मृतवत्सं च मुण्डं च मृगस्य च नरस्य च यप्राप्तोत्यस्ति मालां च विपत्तिस्तस्य निश्चितं रथं करोष्ट्रसंयुक्तं एकाकीयो धीरोहयेत् तत्रस्तोऽपि च जागर्ति मृत्युरेव न संशयः अम्यङ्गिस्तो हविषा क्षीरेण मधुनापि च तक्रेणापि गुडेनैव पीडा तस्य विनिश्चितम् रक्ताम्बरधरां नारीं रक्तमाल्यानुलेपराम् उपगूहति यस्वप्ने तस्य व्याधिर्विनिश्चितम् पतितान्नकरेषांश्च निर्वाणाङ्गारमेव च भस्मपूर्णां चितां दृष्ट्वा लभते मृत्युमेव च
स्मशानं शुष्ककाष्ठं च तृणानि लोहमेव च शमीं च किं चित्कृष्णाश्वं दृष्ट्वा दुःखं लभे ध्रुवम् पादुकां फलकं रक्तं पुष्पमाल्यं भयानकम् माशं मसूरम् उद्गम्बा दृष्ट्वा सद्यो व्रणं लभेत् कटकं सरटं काकं भल्लूकं वानरं गवम् पोयं गात्रमलं स्वप्ने केवलं व्याधिकारणम् भग्नभाण्डं क्षतं शूद्रं गलत्कुष्ठं च रोगिणं रक्ताम्बरं च जटिलं सूकरं महिषं करम् अन्धकारं माघोरं मृतजीवं भयङ्करम् दृष्ट्वा स्वप्ने योनिलिङ्ग विपत्तिं लभते ध्रुवम् कुभेशरूपं मृच्छं च यमदूतं भयङ्करम् पाशहस्तं पाशशस्त्रं दृष्ट्वा मृत्युं लभे नरः ब्रह्मणो ब्राह्मणी बाला बालको वा सुतसुता विलापं कुरुते कोपा दृष्ट्वा दुःखमवाप्नुयात् कृष्णं पुष्पं च तन्माल्यं सस्यं शस्त्रास्त्रधारिणं म्लेच्छां च विकृताकारं दृष्ट्वा मृत्युं लभे ध्रुवम् त्यक्तप्राणं मृतं दृष्ट्वा मृत्युं च लभते ध्रुवम् मत्यादि धारयेद्यो हि तद्भ्रातुर्मरणं ध्रुवम् वाद्यं च नर्तनं गीतं गायनं रक्तवाससं मृदङ्गवाद्यमानं तं दृष्ट्वा दुःखं लभे ध्रुवम् छिन्नं वापि कबन्धं वा विकृतं मुक्तकेशिनम् क्षिपं नृत्यं च कुर्वन्तं दृष्ट्वा मृत्युं लभे नरः मृतवापि मृतावापि कृष्णाम्लेच्छा भयानका उपगूहति यं स्वप्ने तस्य मृत्युर्विनिश्चितम् येषां दन्ताश्च भग्नाश्च केशाश्चापि पतन्ति हि धनहानिर्भवेत्तस्य पीडा वा तच्छरीरजा उपद्रवन्ति यं स्वप्ने शृङ्गिनो दंष्ट्रिणोऽपि वा बालका मानवाश्चैव तस्य राजकुलद्भयम् छिन्नवृङ्गं पतन्दं च शिलावृष्टिं तोषं क्षुरम् रक्ताङ्गारं भस्मवृष्टिं दृष्ट्वा दुःखमावाप्नुयात् गृहं पतन्तं शैलं वा धूमकेतुं भयानकम् भग्नस्कन्दं तरोर्वापि दृष्ट्वा दुःखमवाप्नुयात् रतगेह शैलवृक्ष गोहस्थितुर गाम्बरात् भूमौ पतति यस्वप्ने विपत्तिस्तस्य निश्चितम् उच्चै पतन्ति गर्देषु भस्माङ्गारयुतेषु च क्षारकुण्डेषु चूर्णेषु मृत्युस्तेषां न संशयः बलाद् गृह्णाति दुष्टश्च छत्रं च यस्य मस्तकात् पितुर्नाशो भवेत् तस्य गुरोर्वापि नृपस्य वा सुरभिर्यस्य गेहा च याति त्रस्ता
सवत्मिका प्रयाति पापिनस्तस्य लक्ष्मीरपेव सुन्दरा पाशेन कृत्वा बद्वं च यं गृहीत्वा प्रयान्ति च यमदूताश्च ये म्लेच्छास्तस्य मृत्युर्विनिश्चितम् गणको ब्राह्मणो वापि ब्रह्मणि वा गुरुस्तथा गणको ब्राह्मणो वापि ब्राह्मणि वा गुरुस्तथा परिरुष्टशपतियं विपत्तिस्तस्य निश्चितम् तिरोधीनस्य काकाश्च कुक्कुटा भल्लुकास्तता पतन्त्यागत्य यद्गात्रे तस्य मृत्युर्न संशयः महेशा भल्लुका उष्ट्रा शूकरा गर्दभास्तता रुष्टा धावन्ति यं स्वप्ने स रोगे निश्चितं भवेत् रक्तचन्दनकष्टाणि घृतक्तानि जुहोति यः गायत्र्याश्च महस्रेण तेन शान्तिर्विधीयते सहस्रदा चपेद्यो हि भक्त्यैनं मधुसूदनम् निष्पाणो हि भवेत् सोऽपि दुःस्वप्न सुस्वप्नो भवेत् अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव हे तन्नामाष्टकं शुभम् शुचिपूर्वमुखप्राज्ञो दशकृत्वश्च यो जपेत् निष्पापोऽपि भवेत् सोऽपि दुःस्वप्न शुभवान् भवेत् विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं भक्त्या चेमाणि नामानि दशभद्राणि यो जपेत् शतकृत्यो भक्तियुक्तो जप्त्वा निरोगतां व्रजेत् लक्षधाहि जपेद्यो हि भन्दनान्मुच्यते ध्रुवम् जप्त्वा च दशलक्षं च महावन्द्या प्रसूयते अविश्वासे यत शुद्धो दरिद्रो धनवान् भवेत् शतलक्षं च जप्त्वा च जीवन्मुक्तो भविन्नरः ॐ नमः शिवं दुर्गां गणपतिं कार्तिकेयं दिनेश्वनं धर्मं गङ्गां च तुलसीं राधां लक्ष्मीं सरस्वतीं नामान्येतानि भद्राणि जले स्नात्वा च योजयेत् वाञ्छितं च लभेत् सोऽपि दुःस्वप्न शुभवान् भवेत् ॐ ह्रीं क्लीं पूर्वदुर्गतिनाशिन्यै महामायायै स्वाहा कल्पवृक्षो हि लोकानां सन्त्रसप्तदशाक्षरः शुचिश्च दशधा जप्त्वा दुःस्वप्न सुखवान् भवेत् शतलक्ष जपेनैव मन्त्रसिद्धिर्भवेन्नृणाम् सिद्धमन्त्रस्तु लभते सर्वसिद्धिं च वाञ्छितम् ॐ नमो मृत्युञ्जयायेति स्वाहान्तं लक्षधा जपेत् दृष्ट्वा च मरणं स्वप्ने शतायुश्च भविन्नरः पूर्वोत्तरमुखो भूत्वा स्वप्नं प्राज्ञे प्रकाशयेत् काश्यपे दुर्गते नीचे देवब्राह्मणनिन्दके
मूर्खे चैवानभिज्ञे च न च स्वप्नं प्रकाशयेत् अश्वत्थे गणके विप्रे पितृदेवासनेषु च आर्ये च वैष्णवे मित्रे दिवा स्वप्नं प्रकाशयेत् इति ते पुण्यमख्यातं कथितं पापनाशनम् धन्यं यशस्यमायुष्यं किं भूय श्रोतुमिच्छसि इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे उत्तरार्धे नारायणनारदसंवादे भगवन्नन्दसंवादे द्रव्यद्वयशीतितमोऽध्यायः।